ृतद्वामानसु पारे नाकं निहितं गुहायं विचत्यदेतत्यदयो विशान्तिः वेदान्तविज्ञानस्तु निश्चितसंन्यासयोगाततया सुदत्सत्वः ते ब्रह्मलोके तु परन्तकाले परं मृतत्परिमुचन्ति सर्वे तारं विभावं वरमेश्वभूतं यत्पुण्डरीकं पुरवद्य सकस्तम् तथा विहारं गगनं विशोकस्तस्मिन्यदन्तस्तदुपसितव्यम् यो वेदान्तो सर्वभृत्यो वेदान्ते च प्रसिद्धिज्ञः तस्य प्रकृते निरस्य यः परसमहेश्वरः जरे गुरुचरणं दुष्टरभवसागरतरणं मानसपजरे गुरुचरणं दुष्टरभवसागरतरणं मानसपजरे गुरुचरणं दुष्टरभवसागरतरणं मानसपजरे गुरुचरणं दुष्टरभवसागरतरणम् गुरु जय जय।